ॐ श्रीगणेशाय नमः श्रीकण्ठप्रेमपुत्राय गौरीवामाङ्गवासिने द्वात्रिंशद्रुभयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकधारिणे वल्लभा श्री श्रीगणेशाय मङ्गलं लम्बोदराय शान्ताय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलं पञ्चहस्ताय वन्द्याय पाशाङ्कुशधराय च श्रीमदे गजकर्णाय श्रीगणेशाय मङ्गलं द्वैमाधुराय बालाय हेरम्बाय महात्मने विकटायखुवाहाय श्रीगणेशाय मङ्गलं कृष्णीशृङ्गायचिताय क्षिप्राभीष्टाथदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्बियज्ञसूत्राय सर्वविघ्ननिवारिणे दुर्वादलसपूज्याय श्रीगणेशाय मङ्गलं महाकायाय भीमाय महासेनाग्रजन्मनि त्रिपुरारिवरो धात्रे श्रीगणेशाय मङ्गलं सिन्धूरम्यवर्णाय नागबद्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गलम् विघ्नकर्त्रे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय गदन्ताय श्रीगणेशाय मङ्गलं समस्तगणनाथाय विष्णवे धूमकेदवे त्रैषाय बालचन्द्राय श्रीगणेशाय मङ्गलं चतुर्थीशाय मान्याय सर्वविद्याप्रदायिने वक्रतुण्डाय कूब्जाय श्रीगणेशाय मङ्गलम् ुण्डिने कपिलाख्याय श्रेष्ठाय रणहारिणे उद्दण्डोद्दण्डरूपाय श्रीगणेशाय मङ्गलं कष्टहत्रे द्विदेहाय भक्तेष्ट जयदायिने विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वडवे लोकगुरवे श्रीगणेशाय मङ्गलं श्रीचामुण्डा सुपुत्राय प्रसन्नवदनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलं श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलं श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम्